नमस्ते प्रिय प्रेक्षकः। अत्र श्रीमदा वेदव्यासेन विरचितायाः भगवद्गीतायाः कर्मसन्न्यासयोगमिति पञ्चम अध्यायात् समुद्धृतः 11तमः श्लोकः अहमत्र पठामि। कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वात्मशुद्धये। आदौ श्लोकस्य पदच्छेदः। कायेन मनसा बुद्ध्या केवलैः इन्द्रियैः अपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वा आत्मशुद्धये। अनन्तरम् अन्वयः। योगिनः सङ्गं त्यक्त्वा आत्मशुद्धये कायेन मनसा बुद्ध्या केवलैः इन्द्रियैः अपि कर्म कुर्वन्ति। अन्ते श्लोकस्य सारांशश्च। कर्मयोगिनः फलासक्तिं विना आत्मशुद्ध्यर्थं देहमनोबुद्धिभिः केवलम् इन्द्रियैश्च कर्माणि कुर्वन्ति। धन्यवादः।